श्री गुरुभ्यो नमः हरिः ओम् शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजानन पद्मार्कं गजानन महर्निशम् अनेकदन्तं भक्तानां एकदन्तं नुपास्महे वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं कृष्णं कमलपत्राक्षं पुण्यश्रवणकीर्तनं वासुदेवं जगद्योनिं नौमि नारायणं गुरुं श्रीगुरवे नमः मध्वाचार्यगुरवे नमः श्री त्रिविक्रमपण्डिताचार्यगुरवे नमः ॐ अथ हरिवायुस्तुतिः अथ श्रीनिवासश्रीनखस्तुतिः पां त्वस्मान् पुरुहूतवैरिबलवन्मातङ्गमद्यद्घटा कुम्भोच्छात्रिविपाटनाधिकपटुः प्रत्येकवज्रायिताः श्रीमत्कण्ठीरवास्य प्रततसुनखरा दारितारादिदूरः प्रध्वस्तध्वान्तशान्तप्रविदितमनसा भावितानाकिवृन्दैः लक्ष्मीकान्तसमं ततोऽपि कलयन् नैवेशितुस्ते समम् अस्याम्युत्तमवस्तु दूरतरतोपास्तं रसोयोष्टमः यद्रोषोत्करदक्षनेत्रकुटिलप्रान्तोत्थिताग्निस्फुरतु खद्योतोपमविस्फुलिङ्गभसिताः ब्रह्मेशशक्रोत्कराः इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिता श्रीनृसिंहनखस्तुतिः सम्पूर्णम् कृष्णार्पणमस्तु अथ श्रीहरिवायुस्थितिः श्रीमद्विष्वङ्घ्रिनिष्ठा अधिगुणगुरुतमः श्रीमदानन्दतीर्थ त्रैलोक आचार्यप्रादुज्ज्वलजलजलसतु पांसवो अस्मान् पुनन्तु वाचां यत्र प्रणेत्री त्रिभुवनमहिता शारदा शारदेन्दुः ज्योत्स्ना भद्रस्मित श्री धवलित ककुभो ककुभा प्रेम भारंभ भारा उत्कंठा कुंठ कोलाहल जव विदिता जस्र सेवानुवृद्धा प्राज्ञात्मज्ञाना धूतांध तमस सुमनो मौलिरत्नावलीनां भक्त्युद्रेकावगाढप्रकटनसघटात्कार संघृष्यमाण प्रान्तप्राज्ञङ्घ्रिपीठोत्थितः कनकरजः पिञ्जरारञ्जिताशाः जन्माधि व्याध्युपाधिप्रतिहतिविरहप्रापकाणाङ्गुणानाम् अग्र्याणां नर्पकाणां चिरमुदितचिदानन्द सन्दोहदानाम् एतेषामेष दोष प्रमुषितमनसो द्वेषिणां दूषकाणां दैत्यानामर्थिमन्धे तमसि विदधतां संस्तवेनास्मि शक्तः अस्याविष्कर्तुकामं कलिमलकलुषेऽस्मिन् जने ज्ञानमार्गं वन्द्यं चन्द्रेन्द्ररुद्र द्युमणिफणिवयोः नायकनायकजैर्यौर्यहाद्या मध्वाख्यं मन्त्रसिद्धं किमुत कृतवतो मरुतस्यावतारं पातारं पारमेष्ठ्यं पदमपविदः प्राप्तुरापन्नपुंसाम् उद्यद्विद्युत्प्रचण्डां निगरुतिनिकरव्याप्तलोकावकाशो बिभ्रद्भीमो भुजयोऽभ्युदित दिनकराभाङ्गदाढ्यप्रकाण्डे वीर्योद्धार्याङ्गदाग्र्यां नयमिह सुमतिं वायुदेवो विदध्यातु
अध्यात्मज्ञं ज्ञाननेतायति वरमहितो भूमिभूषामणिर्मे संसारोत्तापनित्योपशमदसदय स्नेहहासहं बुभूर प्रोच्यद्विद्यावनद्य द्युतिमणिकिरणश्रेणी सम्पूरिता सह श्रीवत्साहिवासोचित तरसरल श्रीमदानंदतीर्थक्षीरहम्बोधि विभिन्याद्भवदनभीमतं भूरिभेभूतिहेतुः मूर्धन्येषोऽञ्जलिर्मे दृढतरमिहितं यते बध्यते बन्धपाशः क्षेत्रे धात्रे सुखानां भजति भुवि भविष्यद्विधात्रे द्युवर्त्रे अत्यन्तं सन्ततं त्वं प्रतिशपदयुगे हन्त सन्तापभाजाम् अस्माकं भक्तिरेकां भगवतौ तते माधवस्याथ वायो साभ्रोष्णाधीषु शुभ्रप्रभा अभयनभो भूरिभूभृद्विभूतिः भ्राजिष्णुर्भूर्भुवनां भवनपिविहो भेदि बभ्रे बभूवे येन भ्रो विभ्रमस्ते भ्रमयतु सुभृशं बभ्रुवद्दुर्भृताशां भ्रान्तिर्भेदावभासाः इति भयमपि भो पुक्ष्यतां भोक्ष्यतामायि भिक्षुं ये अमुं भावं भजन्ते सुरमुखसुजनाराधितले ते तृतीयं भासन्ते भासुरैः ते सहचरचलितेश्चामरैः चारुवेषाः वैकुण्ठे कण्ठलग्नस्थिरशुचि विलसत्कान्तितारुण्यलीला लावण्या पूर्णकान्ता कुचभर सुलभाश्लेषसम्मोदसान्द्राः आनन्दान्मन्दमन्दा ददति मरुता कुन्दमन्दार नन्द्यावर्ता मोदान्दधानां मृदुपदमुदितोत्कीतकैः सुन्दरीणां वृन्दैरावञ्जमुक्तेन्वहिमगु मदनमहिन्मदनाहीन्द्रदेवेन्द्रसेव्ये मौकुन्दे मन्दिरेऽस्मिन्नविरतमुदयन्मोदिनां देवदेव उत्तप्त अत्युत्कटत्विटो प्रकटकटकटध्वानसङ्घट्टनोद्यद्विद्युत् व्यूढस्फुलिङ्गप्रकरविकरणोत्कथिते बाधिताङ्गान् उद्गाढं पत्यमाना तमसि तदयितः किङ्करैः पङ्किलेते पङ्क्तिर्ग्राम्णां गरिम्णां क्लपयति भवद्वेषिणो विद्वदाद्य अस्मिन्नस्मद्गुरूणां हरिचरणतिरध्यान सन्मङ्गलानां युष्माकं पार्श्वभूमिं धृतरण रणिकः स्वर्गसेव्यां प्रपन्नसेव्यां प्रपन्नः यस्तूदास्ते सास्ते अधिभवमसुलभ क्लेशनिर्मूकमस्त प्रायानन्दं कथं चिन्नवसु सततं पञ्चकष्टेति कष्टे क्षुत्क्षामान् रुक्षरक्षो रदखरनखर क्षुण्णविक्षोभिताक्षान् आमग्नानन्दनान्धकूरे कूपे क्षुरमुखमुखरैः पक्षिभिर्विक्षिताङ्गान् भूयासृन्मूत्रविष्टाकृमिकुलकलिले तक्षणक्षिप्तशक्त्याद्यस्त्रव्रातार्द्रितान् स्वद्विष उपजिहते वज्रकल्पाजलूकाः मातर्मे मातरिस्वं पितुरतलगुरो भ्रातरिष्टात्तबन्धो स्वामिन् सर्वान्तरात्मन् अजरजरयितः जन्ममृत्यु मायां जन्ममृत्यामयानां गोविन्दे देहि भक्तिं भवति च जगन्नुर्चितां निर्निमित्तां निर्व्याजां निश्चलां सद्गुणगणबृहतीं शाश्वतीमासुदेव
विष्णो अत्युत्तमत्वादखिल गुण गणैस्तत्र भक्तिं गिरिष्ठां संश्लिष्टे श्रीधराभ्याम् अमुमथ परिवारात्मना सेवकेषु यः सन्नद्धे विरिञ्चि श्वसन विहग विहगपानन्त रुद्रेन्द्रपूर्वेषु आज्ञेयं तारतम्यं स्फुटमवति सदा वायुरस्मद्गुरुस्तम् तत्त्वज्ञान मुक्तिभाजः सुखयसि गुरो योग्यता तारतम्यात् आधत्से मिश्रबुद्धिं त्रिदिवानिरय भूगोचरान् नित्यबद्धान् तस्ताविश्रान्धिकाधिकाख्ये तमसि सुबहुलं दुःखयसि अन्यथाज्ञान् विष्णोराज्ञाभिरिक्तं श्रुतिशतमितिहासादि च कर्णयामः वन्देऽहं तं हनूमन्तम् इति महितमहापौरुषे पौरुषो बाहुशाली ख्यातस्ते ग्र्येऽवतारः सहितैः बहुब्रह्मचर्यादिधर्मैः सस्नेहानां सहस्वानहरहर हरहितं निर्दहं देहभाजाम् अम्होमोहापहोय स्पृहयति महतीं भक्तिमद्याभिरामे प्राक्पञ्चाशत्सहस्रैः व्यवहितमहितं योजनैः पर्वतं त्वं यावत्सञ्जीवनाद्यौषध निधिमधिकप्राणलङ्कामनैषीः अद्राक्षीतु उत्पतन्तं तत उदगिरिमुत्पाटयन्तं गृहीत्वा यान्तं खे राघवाङ्कौ प्रणतमपि तदेकक्षणे त्वां निलोकः क्षितः क्षिप्तः पञ्चाशत्सलीलं शतमतुलमते योजनानां स उच्चा तावद्विस्तारवंश्चापि उपललवैव व्यग्रबुद्ध्या त्वयातः स्वस्था स्वस्वस्थानस्थिताति स्थिरशकलशिलाजालसंश्लेषनष्ट छेदाङ्कप्रागिवाभूतु कपिवरवपुषः ते नमः कौशलाय दृष्ट्वा दृष्टाधिपोरः स्फुटित कनकसद्धर्मदृष्टिस्थिकूटम् निष्पिष्टं नाटकाद्रिप्रकटतटतटाकान्ति शङ्को जनाभोजनोऽभूतु येनादौ रावणारि प्रियनटनपटुः मुष्टिरिष्टं प्रदिष्टुं प्रदेष्टुं किं नेष्टे मे सतेष्टात्पदकट कतिकिटीं कतिटिकोटे मामा भामृष्टकाष्ठ द्रव्यादेशप्रणीति द्रुहिणहरवरावच्चरक्षो विघाता अज्यासेवोद्यद्दयार्द्रः सह भुजमकरोतु रामनामामुकुन्दः दुष्प्रापे पारमेष्ट्ये करतलमतुलं मूर्ध्निविन्यस्य धन्यं तन्वन्भूयः प्रभूत प्रणयविकसिताब्जेक्षणस्त्वेक्षमाणः जघ्ने निघ्नेन विघ्नो बहुलबलभकध्वंसनाद्यैनशोचतु विप्रानुक्रोशपासैः असुविधृतिसुखस्यैकचक्रजनानां तस्मादेव देव कुर्मः कुरुकुलपतये कर्मणा च प्रणामान् किर्मीरं दुर्मतीनां प्रथमम् अथ च यो नर्मणा निर्ममाथ शोचद्विप्रानुक्रोश पासैः असुविधृतिसुखस्य सो असुविश्रुधि मीन्स् असु इस् प्राणास् सो हि हेस् प्रोटेक्टेड् दि प्राणास् आफ् दि बाय् अण्ड् आल्सो आल् दि पीपल् लिविङ्ग् इन् दि एकचक्रनगर सो हि हेस् डन् तस्मादेव कुर्मः कुरुकुलपतये
कर्मणा च प्रणामान। सो किर्मीरं दुर्मतीनां प्रथमं अथ च यो नर्मणा निर्ममाथ निर्मृद्गन्नत्ययत्नं विचर वरजरासन्धकाय स्थित सन्धीन् अस्थि सन्धीन् युद्धे त्वं स्वध्वरे वा पशुमिव। Please be noting that va and pasu to be separated. Va pasu, if you read, you will not be able to make sense. So that's why it's important that the editor must take care to see that there is a proper splitting of the words. Anyway, in my text, if you are seeing, here it is called, here in this Kannada version it is clear, but here, pasu miva damayan vishnu paksha vidit isham यावत् प्रत्यक्षभूतं निखिल मखभुजं तर्पयामासितासौ तावत्यायोजि तृप्त्या किमु वद भगवन् राजसूयाश्वमेधे। 24 श्लोक वेरी ब्यूटिफुल वन। क्षेलाक्षीणाट्टहासहम् अन्तवर दवरण मरिहन् उद्गदोद्दाम बाहो बह्वक्षौहिण्यनीक क्षपण सुनिपुणं यस्य सर्वोत्तमस्य शुश्रूषार्थं चकर्थ स्वयमयमथ संवक्तुमानन्दतीर्थ श्रीमन् नामन् समर्थः त्वमपि युवयोः पादपद्मं प्रपद्ये युवयोः पादपद्मं प्रपद्ये। सो ऐ जस्ट रीड एंड स्टॉप। क्षेलाक्षीणाट्टहासं तवरणमरिहन्नुद्गदोद्दामबाहो बह्वक्षुहिण्यनीकक्षपणसुनिपणं यस्य सर्वोत्तमस्य शुश्रूषार्थं चकर्थ स्वयमयमथ संवक्तुमानन्दतीर्थ श्रीमन्नामन् समर्थः त्वमपि हे युवयोः पादपद्मं प्रपद्ये। ॐ शान्ति शान्ति शान्ति। सर्वं श्री गुरुचरणारविन्दार्पणमस्तु। सर्वं श्रीकृष्णार्पणमस्तु। सर्वं श्रीमातृचरणारविन्दार्पणमस्तु। ॐ तत्सतु।